ओम श्री गणेशाय नमः। राहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। आर्धकार्यः सदा क्रोधी चन्द्रादित्यविमर्दनः। रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः। ग्रहराजसुधापायी राकातीत्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः। विन्धुतुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति कैवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रम् उत्तमम्। संततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। आर्धकार्यः सदा क्रोधी चन्द्रादित्यविमर्दनः। रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः। ग्रहराजसुधापायी राकातीत्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः। विन्धुतुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति कैवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रम् उत्तमम्। संततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। आर्धकार्यः सदा क्रोधी चन्द्रादित्यविमर्दनः। रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः। ग्रहराजसुधापायी राकातीत्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः। विन्धुतुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति कैवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रम् उत्तमम्। संततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। आर्धकार्यः सदा क्रोधी चन्द्रादित्यविमर्दनः। रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः। ग्रहराजसुधापायी राकातीत्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः। विन्धुतुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः। पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति कैवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रम् उत्तमम्। संततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः। आर्धकार्यः सदा क्रोधी चन्द्रादित्यविमर्दनः। रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः। ग्रहराजसुधापायी राकातीत्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः।
विन्धुत्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति कैवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सन्ततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम। ओम श्री गणेशाय नमः। राहु स्तोत्रम। राहुर्दानव मंत्री च सिंहिका चित्तनंदनः अर्धकार्यः सदा क्रोधी चंद्रादित्य विमर्दनः रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः ग्रहराज सुधापायी राकातीत्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः विन्धुत्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति कैवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सन्ततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम। ओम श्री गणेशाय नमः। राहु स्तोत्रम। राहुर्दानव मंत्री च सिंहिका चित्तनंदनः अर्धकार्यः सदा क्रोधी चंद्रादित्य विमर्दनः रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः ग्रहराज सुधापायी राकातीत्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः विन्धुत्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति कैवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सन्ततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम। ओम श्री गणेशाय नमः। राहु स्तोत्रम। राहुर्दानव मंत्री च सिंहिका चित्तनंदनः अर्धकार्यः सदा क्रोधी चंद्रादित्य विमर्दनः रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः ग्रहराज सुधापायी राकातीत्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः विन्धुत्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति कैवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सन्ततं पठेतयस्तु जीवेद्वर्षशतं नरः। ओम श्री राहु स्तोत्रम संपूर्णम। ओम श्री गणेशाय नमः। राहु स्तोत्रम। राहुर्दानव मंत्री च सिंहिका चित्तनंदनः अर्धकार्यः सदा क्रोधी चंद्रादित्य विमर्दनः रुद्रो रुद्रप्रियो दैत्यः स्वैर्भानुर्भानुर्भीतिदः ग्रहराज सुधापायी राकातीत्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठ हृदयाश्रयः विन्धुत्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडा करो द्रष्टो रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति कैवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशूंस्ततः ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं
सन्ततं पठेतयस्तु जीवेद्वशरशतं नरः। ॐ श्री राहु स्तोत्रम संपूर्णम्।